श्रीमन्नारायणीयम् दशकम् 26 गजेन्द्रमोक्षः। इन्द्रद्युम्न पाण्ड्यखण्डादिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायाम् मग्नधीरालुलोके नैवागस्त्यम् प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः संवृतः क्रोधभारः स्तब्धात्मा त्वम् हस्तिभूयम् भजेति शप्त्वा तैनम् प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वम् त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्बोधे मध्यभाजित्रिकूटे क्रीडन् शैले यूथपोऽयम् वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानाम् कुत्र नोत्कर्षलाभः। स्वेन स्तेम्ना दिव्यदेशस्य शक्त्या सोऽयम् खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्याम् यूथैः सार्धम् त्वत्प्रणुन्नो बिरेमे। हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनम् हस्तिनम् पाददेशे शान्त्यर्थम् हि श्रान्तिदोषि स्वकानाम्। त्वत्सेवाया वैभवाद्दुर्निरोधम् युध्यन्तम् तम् वत्सराणाम् सहस्रम् प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तम् हस्तिवर्यम् व्यदास्वम्। आर्तिव्यक्तप्रार्थनज्ञानभक्तिः शुण्डो क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तम् निर्विशेषात्मनिष्ठम् स्तोत्रश्रेष्ठम् सोऽन्वगादीत् परात्मन्। श्रुत्वा स्तोत्रम् निर्गुणस्तम् समस्तम् ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वम् भूरि कारुण्यवेगात् ताक्ष्यारूढप्रेक्षितो भूपुरस्तात्। हस्तीन्द्रम् तम् हस्तपद्मेन धृत्वा चक्रेण त्वम् नक्रवर्यम् व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यम् प्राप्य देदीप्यते स्म। एतत् वृत्तम् त्वाम् च माम् च प्रगेयो गायेत् सोऽयम् भूयसे श्रेयसे स्यात् इत्युक्त्वैनम् तेन सार्धम् गतस्त्वम् धिष्ण्यम् विष्णो पाहि वातालयेश। नारायण अखिल गुरो भगवान् नमस्ते।